सर्वेभ्यः गणसदस्येभ्यः नमो नमः। शिक्षकदिवसात् पूर्वमेव अहं स्वविचारान् प्रस्तोतुमिच्छामि। गुरुर्ब्रह्मा, गुरुर्विष्णुः, गुरुर्देवमहेश्वरः, गुरुसाक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। गुरुः ब्रह्मा इव षष्ठा अस्ति। सः छात्राणां चरित्राणां निर्माता अस्ति। यथा ब्रह्मा सृष्टिं रचयति तथा गुरुः अपि छात्ररूपिकां सृष्टिं सर्जयति। गुरुर्विष्णुः, गुरुविष्णु इव व्यापकः अस्ति। तस्य मनसि सर्वेषां कृते समानस्नेहः, समान आदरः एव विद्यते। स सर्वेषां कृते समदर्शी अस्ति। गुरुर्देव महेश्वरः, गुरुः देवः, देवः इव दिव्यगुणयुक्तः। गुरुः असामान्यः। गुरुः स्थानं देवः इव अत्र कल्पितम् अस्ति। यथा देवाः दिव्यगुणयुक्ताः सन्ति तथा गुरुः अपि दिव्यगुणैः सुशोभितः अस्ति। देवाः न साधारणजनानां कृते दृश्यन्ते, परन्तु गुरुः सर्वेषां कृते दृश्यते। अतः गुरोः स्थानं प्रत्यक्षतया सर्वेषां कृते सम्भवत्वात् तस्य षष्ठत्वमपि वर्तते। गुरुः साक्षादेव अस्माकं शङ्कां दूरीकरोति, अस्मान् सन्मार्गम् एव उपदिशति। गुरुः देवेभ्यः न तु एव न्यूनतरः अस्ति। गुरुमहेश्वरः, महेश्वरः महान् ईश्वरः, महेश्वरः महेश्वरः शिव इव स सर्वेषां कृते आश्रयदाता अस्ति। तस्मिन् महत्त्वगुणाः विद्यन्ते। उदारदर्शिता, समदर्शिता, सहिष्णुता इति अनेके गुणाः सन्ति। स महेश्वरः, महान् ईश्वरः, ईश्वरात् अपि श्रेष्ठः महेश्वरः। कथं महेश्वर कदाचित् क्रोधरूपः भवति, छात्राणां चरित्राणां यथा दुष्टानां संहारं महेश्वरः करोति, अयमपि गुरुः किं करोति? छात्राणां दुश्चरित्राणां कुसंस्काराणाम् एव संस्कारं करोति। तेभ्यः नवीनज्ञानं प्रदाय छात्राणां बुद्धौ परिवर्तनं समानयति। गुरोः भूमिका न तु न्यूना वर्तते, किञ्चिदपि न इच्छति अन्येभ्यः। छात्राणाम् उन्नतिः एव गुरोः आत्मसन्तोषः अस्ति। धनादपि अधिकम् आनन्दकरं भवति। यथा आत्मजानां कल्याणे गुरुः नन्दति, तथा एव छात्राणां साफल्येव गुरुः समानम् आनन्दं प्राप्नोति। तो एवं भूतः गुरुः अस्ति, तेषां सम्मानः समाजे सर्वत्र भवति,
परन्तु एतदपि चिन्तनीयम् अस्ति यत् यदि गुरोः भूमिका ईदृशी महत्त्वपूर्णा वर्तते, ये गुरवः सन्ति तेषामपि चरित्रं सर्वोत्तमं स्यात्। यदि चारित्रिकी त्रुटि भवति, व्यवहारे दोषाः भवन्ति, तर्हि गुरोः सम्माने एव न्यूनता समायाति। तदा गुरुः न तु गुरुपदवाच्यः भवति। अतः गुरुः यथा गरीयान् वर्तते, वरेण्यः वर्तते, वरेण्यः वर्तते, एतादृशः कर्म अपि कृत्वा स्ववरेणत्वस्य स्वगुरुत्वस्य एव महत्त्वम् अक्षुर्णं स्थापयति इति। अत्र कदाचित् एवं कथितम् अस्ति, अनधीत्य गुरोः अग्रे प्रतिभाति कथं श्रुतिः। यस्य पठनं पाठनं गुरोः समीपे न भवति, तस्य श्रुतिज्ञानं वेदज्ञानमपि न सम्भवति। अशिष्य सेवया लाभलोभेन स्यात् गुरुर्लघुः। गुरुः कदापि अशिष्याणां सेवां कृत्वा स्वगुरुत्वस्य लाघवं न कुर्यात्। गुरोः आचार्यरूपः स्वयम् अन्यान् शिक्षयत् अन्यान् स्वकीयस्य आचरणेन उत्तमं कर्तुम् अनुप्रेरयति। सः प्रथमम् उत्तमं करोति, अन्येभ्यः अपि उत्तमं कर्तुं स्वव्यवहारेण प्रभावयति। अतः गुरुः आचार्यरूपः अस्ति, वास्तवेन आचार्यरूपः एव गुरोः एकं महनीय अनुरूपम् अस्ति। यथा व्यवहारेण सर्वे शिक्षन्ति, न तु एव अन्येन माध्यमेन, प्रयोगप्रधानं विद्या, प्रयोगेण छात्राः लर्निङ्ग् बै डूयिङ्ग्, प्रयोगेण छात्राः जनाः वा अधिकं शिक्षन्ते। महात्मा गान्धी मौनव्रतं धारयति स्म, मौनेन अपि स जनेभ्यः सत्कारं कर्तुं प्रेरयति स्म। आचार्यस्य व्यवहारे दोषः न भवेत्। यदि आचार्यस्य दोषः भवति, व्यवहारे त्रुटिः भवति, सः दोषः अपि सङ्क्रमितः भवति शिष्याणां कृते। अतः आचार्यस्य व्यवहारे अपि शुद्धता भवेत्। गुरूणाम् आज्ञा कदापि एव न तु लङ्घनीया भवेत्। गुरोः यथा कथयन्ति छात्राणां कृते, सा आज्ञा अपि अलङ्घनीया भवेत्। अतः न तु एव यथा द्रोणाचार्यः एकलव्याय एव दक्षिणां दातुं कथितवान्, एतादृशः एव अस्माकं व्यवहारः स्वार्थदृष्ट्या न भवेत्। तो गुरोः आज्ञा अलङ्घनीया अस्ति, परन्तु गुरोः आज्ञा सर्वदा अन्येषां कृते कल्याणकरी भवत्। तो गुरुणां समालोचना न तु कर्तव्या, अनेके सन्ति गुरुणां पृष्ठतः अपि तेषां समालोचनां कुर्वन्ति। एतादृशं समालोचनम् एतादृशी समालोचना न तु एव करणीया। गुरुस्तु दीपवत् मार्गदर्शकः अस्ति। यथा दीपः अन्येषां कृते मार्गं प्रदर्शयति, तथा गुरुः स्वयम् एव कष्टं सोढ्वा अन्येषां कृते दीपवत् मार्गं प्रदर्शयति। अतः गुरोः व्यवहारः ईदृशः स्यात्। वयं
दीपकः इव गुरवः दीपकः इव मार्गदर्शकः भवेयुः। तो गुरोः अनेके गुणाः सन्ति। अद्यतनः समाजः गुरोः अनेकाः कामनाः एव मनसि प्राप्तुम् एव अभिलषति। अतः शिक्षकाणां व्यवहारः अपि समाजस्य अनुकूलः भवति। चेत् न भवति तर्हि।